इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको निक्षितः शास्त्री। आदौ मुख्यवार्ताः। विपक्षी दलानां सिन्दूराभियानं बिहारे विशिष्ट गहन संशोधनं चेत्यादिषु अन्य प्रकरणेषु चर्चायाः अभ्यर्थनायानन्तरं द्वयोरेव सदनयोः कार्याचरणं स्थगितम्। महाराष्ट्र सर्वकारेण अद्य बॉम्बे उच्चन्यायालयेन 2006 रेल विस्फोट प्रकरणे सर्वेषां 12 अभियुक्तानां निर्दोषीकरणनिर्णयं विरुध्य सर्वोच्च न्यायालये अभ्यर्थना कृता। अमेरिका देशात् अपाचे हेलिकॉप्टर इति वायुयानानां प्रथमः समूहः भारतम् अद्य प्राप्तः। बांग्लादेशे जातायां विमानदुर्घटनायां मृतकानां संख्या समेध्य 31 सञ्जाता। अपि च जॉर्जिया नगरे फाइड महिला विश्व चषक शतरंज प्रतियोगितायाः उपान्त्यचक्रे दिव्या देशमुख कोनेरू हम्पी च अद्य चीन देशस्य प्रतिद्वन्द्वी क्रीडिकयोः विरुद्धं क्रीडिष्यतः। अथ वार्ताः विस्तरेण। विपक्षी दलानां विरोध प्रदर्शनस्य कारणेन सोमवासरे लोकसभायाः राज्यसभायाः च सदनयोः प्रवर्तमाने कार्याचरणे समुद्भूतायाः बाधायाः अनन्तरं कार्याचरणं सम्पूर्णदिवसाय स्थगितं जातम्। विपक्षिदलैः सिन्दूराभियानं बिहारे विशिष्ट गहन संशोधनं चेत्यादिषु अन्य प्रकरणेषु चर्चायाः अभ्यर्थना कृता आसीत्। यदा लोकसभायाः द्वितीयस्थगनस्य अनन्तरम् अपराह्ने 2 पुनरुपवेशनं समारभत तदा विपक्षी सदस्यैः पुनः उच्चनिर्घोषः समारब्धः। संसदीय प्रकरणमन्त्रिणा किरेन रिजिजू इत्यनेन विपक्षी दलानाम् आलोचना कुर्वता प्रोक्तं यत् सर्वकारः चर्चायै सज्जः अस्ति, परञ्च विपक्षिदलानि चर्चां विहाय व्यवधानम् अचिन्वन्। एतादृशानां दृश्याणाम् अनन्तरमेव राज्यसभायां कार्याचरणस्य स्थगनं सञ्जातम्। महाराष्ट्र सर्वकारेण अद्य बॉम्बे उच्च न्यायालयेन 2006 7/11 रेल विस्फोट प्रकरणे सर्वेषां 12 अभियुक्तानां निर्दोषीकरणनिर्णयं विरुध्य सर्वोच्च न्यायालये अभ्यर्थना कृता। उच्च न्यायालयेन परश्वः प्रकरणमिदं सूचीबद्धं करिष्यते। एतदर्थं सहमति कृता अस्ति। 2006 वर्षे जुलै मासस्य 11 दिनाङ्के घटितेषु विस्फोटेषु मुम्बई नगरस्य उपनगरीय रेल जालपुटे 80-तः अधिकाः जनाः मृताः, नैके च व्रणिताः सञ्जाताः। बॉम्बे उच्च न्यायालयेन ह्यः एव विशेष न्यायालयस्य दोषित्वनिर्णयः परिवर्तितः आसीत्, यतोहि अभियोजनपक्षः आरोपं सिद्धं कर्तुम् असफलः अभवत्। न्यायाधीशैः अवलोकितं यत् प्रयुक्तानां विस्फोटकानां प्रकारस्य विषये अपि किमपि प्रमाणं न संस्थापितम्। प्रस्तुतानि प्रमाणानि दोषारोपणाय पर्याप्तानि न सन्तीति। स्वास्थ्य कारणानि अधिकृत्य ह्यः उपराष्ट्रपति पदात् त्यागपत्र प्रदानानन्तरं श्री जगदीप धनखड़ाय कुशल स्वास्थ्यस्य प्रधानमन्त्रिणा श्री नरेन्द्र मोदिना कामना कृता अस्ति। सार्वजनिक सन्देश पटल माध्यमेन श्रीमोदिना प्रोक्तं यत् भारतस्य उपराष्ट्रपति पदम् अलङ्कुर्वता श्री धनखड़ वर्येण विभिन्न क्षेत्रेषु देशसेवायाः अवसराः समवाप्ताः। अद्य अपराह्ने 12 प्रश्नकालाय समाहूतस्य उपवेशनस्य अनन्तरमेव राज्यसभायाः अध्यक्षत्वेन श्री घनश्याम तिवारी इत्यनेन धनखड़ वर्यस्य त्यागपत्रम् अधिकृत्य गृहमन्त्रालयस्य अधिसूचनायाः विषये सदनं संसूचितम्। प्रातः सदनस्य कार्याचरणावधौ उपसभापतिना हरिवंशवर्येण इदमपि प्रोक्तं यत् भारतस्य उपराष्ट्रपतेः कार्यालये रिक्तिसम्बद्धाः संवैधानिक प्रक्रियाः सूचनाप्राप्त्यनन्तरं संसूचयिष्यन्ते। अवधेयं यत् जगदीप धनखड़ वर्येण स्वास्थ्यकारणानि अधिकृत्य ह्यः उपराष्ट्रपतिपदात् त्यागपत्रं प्रदत्तम्। संस्कृतवार्तायाः संस्करणमिदं इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूज ऑन एआईआर मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति।
भारतीय सेनायाः शक्तौ अभिवृद्धि क्षेत्रे अद्य एकः नवीनः अध्यायः युक्तो अभवत्। अमेरिका देशात् अपाचे हेलिकॉप्टर इति वायुयानानां प्रथमः समूहः भारतं प्राप्तः। एतानि अत्याधुनिक हेलिकॉप्टर वायुयानानि प्रायः वायौ वातकोशाः कथ्यन्ते, यतोहि एतेषाम् उन्नत युद्धक्षमता अभियान्त्रिकी च उच्चस्तरीया वर्तते। उन्नतशस्त्रैः संवेदकैः सर्वविध वातावरणे सञ्चालनक्षमताभिः च सुसज्जितम् इदं यानम्, येन भारतीय सेनायाः विमानयुद्धशक्तिः इतोपि वर्धते। भारतीय वायुसेनया अमेरिकीय सर्वकारेण बोइंग इत्यनेन सह च 2015 तमे वर्षे कृतक्रयसहमत्यनुसारं 22 एतानि अपाचे हेलिकॉप्टर यानानि क्रीतानि। बांग्लादेशे जातायां विमानदुर्घटनायां मृतकानां संख्या 31 सहैव व्रणितानां संख्या च समेध्य 65% यावत् सञ्जाता अस्ति। घटनायाम् अस्यां मृतकानां 20 संख्याकाः शवाः तेषां परिवारसदस्येभ्यः समर्पिताः। सैयदुर रहमानः मोहम्मद यूनसः च अद्य प्रातः नेशनल बर्न एंड प्लास्टिक सर्जरी इंस्टीट्यूट ढाका इत्यत्र वार्ताहरेभ्यः एतां सूचनां प्रायच्छताम्। राष्ट्रपति पदासीना श्रीमती द्रौपदी मुर्मु अद्य उक्तवती यत् राष्ट्राय समाजाय च जीवनसमर्पणं जीवितुं सर्वोत्तमः उपायः अस्ति। राष्ट्रपतिना नवदिल्ली नगरस्य राष्ट्रपति भवने उक्तवक्तव्यं 2018तः 2021 वर्षाणाम् अवधेः कृते 52तमे राष्ट्रपति स्काउट्स एंड गाइड्स पुरस्कार समारोहे प्राकाशयत्। कार्यक्रमेऽस्मिन् राष्ट्रपतिना भारत स्काउट एंड गाइड्स इत्यस्य 16 स्काउट गाइड रोवर्स तथा च रेंजर्स इत्येतेभ्यः तेषाम् अनुशासनाय समाजसेवायै च पुरस्काराः प्रमाणपत्राणि प्रदत्तानि। सभां सम्बोधयति श्रीमती मुर्मुः अवदत् यत् भारत स्काउट एंड गाइड इत्यादयः संस्थाः यूनां मध्ये नैतिकमूल्यैः सह निस्वार्थ सेवायाः देशभक्तेः च आदर्शान् संस्थापयन्ति। तिरुवनन्तपुरम विमानस्थानके जून मासस्य 14 दिनाङ्के आपत्कालीन अवरोहणं कृतवत् ब्रिटिश नौसेनायाः F-35 इति युद्धविमानं पुनः पूर्णतया सम्यक्तया कार्यकरणावस्थायाम् अद्य प्रस्थितवत्। जुलै मासस्य 6 दिनाङ्कतः अस्मिन् स्थले नियुक्तं यूके अभियान्त्रिकदलं विस्तृतम् अनुरक्षणं सुरक्षा परीक्षां च कृतवत्, येन विमानस्य सक्रियसेवाः पुनः प्रारम्भाः भवेयुः। ऋतुविज्ञान विभागेन तेलंगाना, छत्तीसगढ़, जम्मू कश्मीर, लद्दाख, कोंकण, गोवा, तटीय कर्णाटक विदर्भ क्षेत्रेषु अद्य विभिन्न स्थानेषु भीषणादपि भीषणवृष्टेः संभावना व्यक्तीकृता अस्ति। आगामिषु 2-3 दिवसेषु दिल्ली, हरियाणा, चण्डीगढ़, असम, मेघालय, अरुणाचल प्रदेशानां केषुचित् क्षेत्रेषु अपि भीषणवृष्टेः संभावना वर्तते। उत्तराखण्डे विभागेन उत्तरकाशी, देहरादून, टिहरी जनपदानां विभिन्न क्षेत्रेषु भीषणवृष्टेः येलो अलर्ट इति पीतवार्णिकी सञ्चेतना प्रसारिता अस्ति। अधुना क्रीडावार्ताः। जॉर्जिया नगरे फाइड विश्व चषक महिला शतरंज प्रतियोगितायाः उपान्त्यचक्रे दिव्या देशमुख, कोनेरु हम्पी च अद्य चीनदेशस्य प्रतिद्वन्द्वी क्रीडिकयोः विरुद्धं क्रीडिष्यतः। अन्ते मुख्यवार्ताः पुनरेकवारम्। विपक्षी दलानां सिन्दूराभियानं, बिहारे विशिष्ट गहन संशोधनं चेत्यादिषु अन्य प्रकरणेषु चर्चायाः अभ्यर्थनायाः अनन्तरं द्वयोरेव सदनयोः कार्याचरणं स्थगितम्। महाराष्ट्र सर्वकारेण अद्य बॉम्बे उच्चन्यायालयेन 2006 वर्षस्य 7/11 रेलविस्फोट प्रकरणे सर्वेषां 12 अभियुक्तानां निर्दोषीकरणनिर्णयं विरुध्य सर्वोच्चन्यायालये अभ्यर्थना कृता। अमेरिका देशात् अपाचे हेलिकॉप्टर वायुयानानां प्रथमः समूहः भारतं प्राप्तम्। जॉर्जिया नगरे फाइड महिला विश्वचषक शतरंज प्रतियोगितायाम् अद्य उपान्त्यचक्रं भविष्यति इति वार्ताः।